श्रीस्कन्दमातादेव्यै नमः। सिंहासनगता नित्यं पदमाञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मां स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं। धवलवर्णा विशुद्धचक्रस्थितो पञ्चमदुर्गा त्रिनेत्राम् अभयपद्मयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पाटम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलधारिणीं। प्रफुल्लवदना पल्लवधरां कान्त कपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलिनितम्बिनीं। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्वपुच्छसागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां। महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुतां। अतर्क्यरुचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुञ्चितां। नानालङ्कारभूषितां महेन्द्रवाहनाग्रजां विशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां। सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं। तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां। सुशुद्धकालकन्दला सुबृढवृन्दमञ्जुला प्रजायिनी प्रजावती नमामि मातरं सतीं। स्वकर्मकारणे गतिं हरप्रिया च पार्वतीं अनन्तशक्तिकान्तिदा यशोर्थभुक्तिमुक्तिदां। पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। सिंहासनगता नित्यं पदमाञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मां स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं। धवलवर्णा विशुद्धचक्रस्थितो पञ्चमदुर्गा त्रिनेत्राम् अभयपद्मयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पाटम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलधारिणीं।
प्रफुल्लवदना पल्लवधरां कान्त कपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलीनितम्बिनीं नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्वपुच्छसागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुतां अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुञ्चितां नानालङ्कारभूषितां महेन्द्रवाहनाग्रजां विशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पसाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दला सुबृढवृन्दमञ्जुला प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरप्रिया च पार्वतीं अनन्तशक्तिकान्तिदा यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवि पाहि माम् सिंहासनगता नित्यं पदमाञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी या देवी सर्वभूतेषु मां स्कन्दमातारूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं धवलवर्णा विशुद्धचक्रस्थितो पञ्चमदुर्गा त्रिनेत्राम् अभयपद्मयुग्मकरां दक्षिण उरुपुत्रधरां भजे पाटम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलधारिणीं प्रफुल्लवदना पल्लवधरां कान्त कपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलीनितम्बिनीं नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्वपुच्छसागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुतां अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुञ्चितां नानालङ्कारभूषितां महेन्द्रवाहनाग्रजां विशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां
सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पसाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दला सुबृढवृन्दमञ्जुला प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरप्रिया च पार्वतीं अनन्तशक्तिकान्तिदा यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम् सिंहासनगता नित्यं पदमाञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी या देवी सर्वभूतेषु मां स्कन्दमातारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं धवलवर्णा विशुद्धचक्रस्थितो पञ्चमदुर्गा त्रिनेत्राम् अभयपद्मयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पाटम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलधारिणीं प्रफुल्लवदना पल्लवधरां कान्त कपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलिनितम्बिनीं नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्वपुच्छसागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुतां अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुञ्चितां नानालङ्कारभूषितां महेन्द्रवाहनाग्रजां विशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पसाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दला सुबृढवृन्दमञ्जुला प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरप्रिया च पार्वतीं अनन्तशक्तिकान्तिदा यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम् सिंहासनगता नित्यं पदमाञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी या देवी सर्वभूतेषु मां
स्कन्दमातारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं धवलवर्णा विशुद्धचक्रस्थितो पञ्चमदुर्गा त्रिनेत्राम् अभयपद्मयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पाटम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलधारिणीं प्रफुल्लवदना पल्लवधरां कान्त कपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलिनितम्बिनीं नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्वपुच्छसागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुतां अतर्क्यरुचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुञ्चितां नानालङ्कारभूषितां महेन्द्रवाहनाग्रजां विशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पसाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दला सुबृढवृन्दमञ्जुला प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरप्रिया च पार्वतीं अनन्तशक्तिकान्तिदा यशोर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। सिंहासनगता नित्यं पदमाञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी या देवी सर्वभूतेषु मां स्कन्दमातारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं धवलवर्णा विशुद्धचक्रस्थितो पञ्चमदुर्गा त्रिनेत्राम् अभयपद्मयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पाटम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलधारिणीं प्रफुल्लवदना पल्लवधरां कान्त कपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलिनितम्बिनीं नमामि स्कन्दमाता स्कन्दधारिणीं
समग्रतत्त्वसागरं पार गहरां शिवाप्रभासमुज्ज्वलां स्वपुच्छसागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुतां अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुञ्चितां नानालङ्कारभूषितां महेन्द्रवाहनाग्रजां विशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पसाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दला सुबृढवृन्दमञ्जुला प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरप्रिया च पार्वतीं अनन्तशक्तिकान्तिदा यशोर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्।